नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। सौदी अरेबिया राष्ट्रे विदेशपौराः भूसम्पादनं कर्तुं नूतननिर्णयः सर्वकारः करोति। वित्तवैविध्यकारणस्य भागरूपेण भूविक्रयमेखलायां निक्षेपकानां व्यापारिणां च कृते निक्षेपं कर्तुम् अनेन निर्णयेन शक्यते इति सौदी भरणाधिकारिणः प्रख्यापयन्ति स्म। एतद्द्वारा मक्का, मदीना, जिद्दा, रियाद् प्रभृतिषु सुप्रधाननगरेषु विदेशिनः भूनिक्षेपं कर्तुं शक्यन्ते। मक्कादेशे च अब्राज् मक्का, किङ्ग् सल्मान् गेट्, अल् मनार् प्रदेशेषु, मदीनादेशे च उर्वा अल् मदीना, मदीना ज्ञान वित्तनगरप्रदेशेषु, जिद्दा देशे जिद्दा सेण्टर् विशेष 500 प्रदेशाश्च सर्वकारेण चयनं कृताः सन्ति। पूर्वम् इस्लामधर्मिणः एव भूलाभं कर्तुं शक्यन्ते। एनं निर्णयमनुसृत्य विधर्मिणः अपि भूसम्पादनं कर्तुं शक्यन्ते। UAE राष्ट्रे प्रथम दीर्घदूर रेल् यानस्य आरम्भः जून् मासस्य 30 दिने समभवत्। प्रथमघट्टे अबुधाबी फ्युजरा रथ्यान्तरे एव सेवनं करोति। अस्यां रथ्यायां यात्रा दैर्घ्यं च केवलं 1 होरा 45 निमेषाश्च। यात्रासौकर्ये महत् परिवर्तनम् अनेन शक्यते। सेवनं प्रख्याप्य निमिषान्तरे एव एकवारचिटिकाः सम्पूर्णतया आरक्षणं कृतवन्तः आसन्। भाविनि UAE अन्तः राज्येषु अपि यात्रा सेवनम् आगमिष्यति इति अधिकारिणः वदन्ति। धन्यवादः।